अथ पञ्चसन्धियुक्तजटापाठः। ॐ स्वस्ति नो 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 नः स्वस्ति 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 नः स्वस्ति नो नः स्वस्ति स्वस्ति नः न इन्द्र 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 इन्द्रो नो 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 न इन्द्रः न इन्द्र इन्द्रो नो न इन्द्रः इन्द्रो वृद्धश्रवा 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 इन्द्र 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 इन्द्रो वृद्धश्रवाः इन्द्रो वृद्धश्रवा वृद्धश्रवा इन्द्र इन्द्रो वृद्धश्रवाः वृद्धश्रवाः स्वस्ति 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 वृद्धश्रवा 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 वृद्धश्रवाः स्वस्ति वृद्धश्रवाः स्वस्ति स्वस्ति वृद्धश्रवा वृद्धश्रवाः स्वस्ति वृद्धश्रवा इति वृद्धश्रवाः स्वस्ति नः नो नो नः स्वस्ति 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 नः स्वस्ति नो नः स्वस्ति स्वस्ति नः नः पूषा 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 नो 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 नः पूषा नः पूषा पूषा नो नः पूषा पूषा विश्ववेदा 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 पूषा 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 विश्ववेदाः पूषा विश्ववेदा विश्ववेदाः पूषा पूषा विश्ववेदाः विश्ववेदा इति विश्ववेदाः स्वस्ति नो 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 नः स्वस्ति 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 नः स्वस्ति नो नः स्वस्ति स्वस्ति नः नस्तार्क्ष्यस्तार्क्ष्यस्तार्क्ष्यस्तार्क्ष्यो नो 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 नस्तार्क्ष्यः नस्तार्क्ष्यस्तार्क्ष्यो नो नस्तार्क्ष्यः तार्क्ष्यो अरिष्टनेमिररिष्टनेमि ररिष्टनेमिररिष्टनेमिस्तार्क्ष्यस्तार्क्ष्यस्तार्क्ष्यस्तार्क्ष्यो अरिष्टनेमिः तार्क्ष्यो अरिष्टनेमिररिष्टनेमिस्तार्क्ष्यस्तार्क्ष्यो अरिष्टनेमिः अरिष्टनेमिः स्वस्ति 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 स्वस्त्यरिष्टनेमि ररिष्टनेमि ररिष्टनेमि ररिष्टनेमिः स्वस्ति अरिष्टनेमिः स्वस्ति स्वस्त्यरिष्टनेमि ररिष्टनेमिः स्वस्ति अरिष्टनेमिरित्यरिष्टनेमिः स्वस्ति नः नो नो नः स्वस्ति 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 नः स्वस्ति नो नः स्वस्ति स्वस्ति नः नो बृहस्पतिर्बृहस्पतिर्बृहस्पतिर्बृहस्पतिर्नो नो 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 बृहस्पतिः नो बृहस्पतिर्बृहस्पतिर्नो नो बृहस्पतिः बृहस्पतिर्दधातु दधातु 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 बृहस्पतिर्बृहस्पतिर्बृहस्पति
बृहस्पतिर्दधातु बृहस्पतिर्दधातु दधातु बृहस्पतिर्दधातु बृहस्पतिरिति बृहस्पतिः दधात्विति दधातु इति पञ्चसन्धियुक्तो जट पाठः।